ओम नमो भगवते वासुदेवाय। अथ द्वादशोऽध्यायः। मैत्रेय उवाच। इति ते वर्णितक्षत्तः कालाख्य परमात्मनः महिमा वेदगर्भोऽथ यथा स्राक्षीं निबोध मे। ससर्जाग्रे अन्धतामिश्रम् अथ तामिश्रमादिकृत महामोहं च मोहं च तमश्चाज्ञानवृत्तयः। दृष्ट्वा पापीयसीं सृष्टिम् नात्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसान्यांस्ततोऽसृजत्। सनकं च सनन्दं च सनातनमथात्मभूः सनत्कुमारं च मुनीन् निष्क्रियानूर्ध्वरेतसः। तान् बभाषे सुभूः पुत्रान् प्रजाः सृजत पुत्रकाः तन्नैच्छन् मोक्षधर्माणो वासुदेवपरायणाः। सोऽवध्यातः सुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे। धिया निगृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः। स वैरुरोददेवानां पूर्वजो भगवान् भवः। नामानि कुरु मे धातः स्थानानि च जगद्गुरो इति तस्य वचः पात्मो भगवान् परिपालयन् अभ्यधात् भद्रया वाचा मारोदीस्तत्करोमि ते। यदरोदीः सुरश्रेष्ठा सोद्वेग इव बालकः ततस्त्वाम् अभिधास्यन्ति नाम्ना रुद्र इति प्रजाः। हृदिन्द्रियाण्यसुर्व्योम वायुरग्निर्जलं मही सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे। मन्युर्मनुर्महिनसो महान् शिवरुदुध्वज उग्ररेता भवः कालो वामदेवो धृतव्रतः। धीर्वृत्तिरुशनोमा च नियुत्सर्पिरिलाम्बिका इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः। गृहाणीतानि नामानि स्थानानि च सयोषणः एभिसृज प्रजा बह्वीः प्रजानामसि यत्पतिः। इत्यादिष्टः स गुरुणा भगवान् नीललोहितः सत्त्वाकृतिस्वभावेन ससर्जात्मसमाः प्रजाः। रुद्राणां रुद्रसृष्टानां समन्दाद्ग्रसतां जगत् निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कत। अलं प्रजाभिः सृष्टाभिः ईदृशीभिः सुरोत्तम मया सह दहन्दीभिः दिशश्चक्षुर्भिरुल्बणैः तप आतिष्ठ भद्रं ते सर्वभूतसुखावहं तपसैव यथा पूर्वं स्रष्टा विश्वमिदं भवान्। तपसैव परं ज्योतिः भगवन्तमधोक्षजं सर्वभूतगुहावासम् अञ्जसा विन्दते पुमान्। मैत्रेय उवाच। एवमात्मभुवादिष्टः परिक्रम्य गिरां पतिं बाढमित्यमुमामन्त्र्य विवेश तपसेवनम्। अथाभिध्यायतः सर्गं दशपुत्राः प्रजज्ञिरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः। मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः। उत्सङ्गान्नारदो जज्ञे दक्षोऽङ्गुष्ठात् स्वयम्भुवः। प्राणाद् वसिष्ठः सञ्जातो भृगुस्त्वचि करात् क्रतुः पुलहो नाभितो जज्ञे पुलस्त्यः कर्णयोर्षिः। अङ्गिरामुखतोक्ष्णोत्रिः मरीचिर्मनसोऽभवत्। धर्मस्तनाद्दक्षिणतो यत्र नारायणः स्वयम् अधर्मः पृष्ठतो यस्मात् मृत्युर्लोकभयङ्करः। हृदि कामो भ्रुवक्रोधो लोभश्चाधरदच्छदात् आस्याद्वाक्सिन्धवो मेढ्रात् नृदिः पायोरघाश्रय। छायायाः कर्दमो जज्ञे देवहूत्याः पतिप्रभुः मनसो देहदश्चेदम् जज्ञे विश्वकृतो जगत्। वाचं दुहितरं तन्वीं स्वयंभूर्हरतीं मनः अकामां चकमे क्षत्तः सकाम इति न श्रुतम्। तमधर्मे कृतमतिं विलोक्य पितरं सुताः मरीचिमुख्या मुनयो विश्रम्भात् प्रत्यबोधयन् नैतत्पूर्वैः कृतं त्वद्ये न करिष्यन्ति चापरे। यत्त्वं दुहितरं गच्छेः अनिगृह्याङ्गजं प्रभुः तेजीयसामपि ह्येतन्न सुश्लोक्यं जगद्गुरो यद्वृत्तमनुतिष्ठन् वै लोकः क्षेमाय कल्पते। तस्मै नमो भगवते य इदं स्वेन रोचिषा आत्मस्थं व्यञ्जयामास स धर्मं पातुमर्हति।
स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन् प्रजापतिपतिस्तन्वं तत्याज व्रीडितस्तदा तां दिशो जगृहुर्घोरां नीहारं यद्विदुस्तमः कदाचिध्यायतः स्रष्टुः वेदा आसंश्चतुर्मुखात् कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा चातुर्होत्रं कर्मतन्त्रम् उपवेदनयैः सह धर्मस्य पादाश्चत्वारः तथैवाश्रमवृत्तयः विदुर उवाच स वै विश्वसृजामीशो वेदादीन्मुखतो सृजत् यद्यत् येन आसृजद्देवः तन्मे ब्रूहि तपोधन मैत्रेय उवाच ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शस्त्रमिज्यां स्तुतिस्तोमम् प्रायश्चित्तं व्यधात् क्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यं च आसृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणानि पञ्चमं वेदमीश्वरः सर्वेभ्य एव वक्त्रेभ्यः ससृजे सर्वदर्शनः षोडश्युक्तौ पूर्ववक्त्रात् पुरीषनिष्ठु तावथा आप्तोर्यामातिरात्रौ च वाजपेयं सगोसवं विद्यादानं तपःसत्यं धर्मस्येति पदानि च आश्रमांश्च यथासङ्ख्यम् असृजत् सह वृत्तिभिः सावित्रं प्राजापत्यं च ब्राह्मं चाथ बृहत्तथा वार्तासञ्जयशालीनशिलोञ्छ इति वैगृहे वैखानसा बालखिल्यौदुम्बराः फेनपावने न्यासे कुटीचकः पूर्वं बहुवोदोऽहंस निष्क्रियौ आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृदयश्चासन् प्रणवो ह्यस्य दहरतः तस्योष्णिगासील्लोमभ्यो गायत्री च त्वचो विभोः तृष्टुपमांसात् स्नुतोऽनुष्टुप जगत्यस्थिनः प्रजापतेः मज्जायाः पङ्क्तिरुल्पन्ना बृहती प्राणतोऽभवत् स्पर्शस्तस्याभवज्जीवः स्वरो देह उदाहृतः ऊष्माणमिन्द्रियाण्याहुः अन्तस्था बलमात्मनः स्वरासप्तविहारेण भवन्ति स्म प्रजापतेः शब्दब्रह्मात्मनस्तस्य व्यक्ताव्यक्तात्मनः परः ब्रह्मावभाति ततो नानाशक्त्युपबृंहितः ततोपरामुपादाय ससर्गाय मनोदधे ऋषीणां भूरिवीर्याणाम् अपि सर्गमविस्तृतम् ज्ञात्वा तद्हृदये भूयः चिन्तयामास कौरव अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदा न ह्येधन्ते प्रजा नूनं दैवमत्र विघातकम् एवं युक्तकृतस्तस्य दैवं चावेक्षतस्तदा कस्य रूपमभूतद्वेधा यत्कायम् अभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमान् सोऽभूत् मनुस्वायम्भवस्वराड् स्त्रीयासीत् शतरूपाख्या महिष्यस्य महात्मनः तदा मिथुनधर्मेण प्रजा ह्येधाम्बभूविरे स चापि शतरूपायां पञ्चापत्या न्यजीजनत् प्रियव्रतोत्तानपादौ तिस्रकन्याश्च भारत आकूतिर्देवहूतिश्च प्रसूतिरिति सत्तमा आकूतिमृजये प्रादाद् कर्दमायतु मध्यमां दक्षायादात् प्रसूतिं च यत आपूरितं जगत् श्रीहरये नमः इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे द्वादशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।